तथापि ममतावर्ते मोहगर्ते निपातिताः महामायाप्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्राजगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृह्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते तच्चराचरम् सैषा प्रसन्ना वरदा नृणाम् भवति मुक्तये विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि हि सा देवी महामायेति याम्भवान् ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किन्द्विज यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भव यत श्रोतुमिच्छामि त्वत्तो वर ऋषिरुवाच नित्यैव सा जगन्मूर्त्तिस्तया सर्वमिदन्ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयताम् मम